विषयः व्याकरणे सार्वधातुके यक् इति सूत्रभाष्यार्थः। प्रस्तोत प्राचार्यः सोति नागराजः बेंगलूरु। अत्र प्रतिपाद्यविषयाः मङ्गलाचरणम् आरम्भे, अनन्तरं विकरणप्रकरणविषये, विकरणार्थविषये च, तदनन्तरम् अर्थविषये भाष्ये ये विचाराः प्रस्तूयन्ते, भावे प्रथमविचारः प्रस्तोष्यते, तदनु तिङ्कृतोः भावे भेदः तद्विषये भाष्ये समाधानं च प्रस्तूयते। अनन्तरम् अस्मिन् काचित् शङ्का, शक्तिमतोर्विषये विचारः, कैयटे शेखरे च उक्तविचाराः। तदनन्तरम् आश्रयभेदात् पुनः शङ्का भाष्ये, तिङ्कृतोः भावे भेदः। अनन्तरं भावे वचनविषयं, तिङि च सति प्रयोजने इति वक्ष्यते। तदनन्तरं कश्चन अवान्तरविचारः, तत्रत्य भाष्यस्य भावः। अनन्तरं तिङ्कृतोः भावविषये बीजभूतं वैषम्यं द्रव्यवद्भावः इति प्रतिपाद्यते। तदनु क्रियासमवाये भेदः द्रव्यसमवायात् विषयभेदात् इति निरूप्यते। अनन्तरं तृतीयं वैलक्षण्यं, तद्विषये शङ्कासमाधाने च, अन्ते अन्तिमं वैलक्षण्यं निगमनं च क्रियते। देवीं वाच